प्रविष्टः। वरुणदेवता आसन पवित्रकरणे विनियोगः। ॐ पृथिवी त्वामधीता लोका देवी च विष्णुनादितः पञ्च च धारणं मा देवी पवित्रं कुरु चासनं। पृथिव्यै नमः, आधारसत्ताय नमः, कमलाय नमः, विमलाय नमः, रत्नगर्भाय नमः। सर्वोपचारार्थे आनन्दं दक्षतानि पुष्पं समर्पयामि। ॐ पृथिव्यै नमः। तदन्त कुलदेवताभ्यो नमः, ध्यानं कुर्यात्। ॐ कुलानां शुभदा शान्तिः सर्वदा कुलवर्धनम् आयुः बलं यशो देहि कुलदेवाय नमस्तुते। जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमस्तुते। कुलदेवताभ्यो नमः, कुलदेवीभ्यो नमः, ध्यानं ध्यानार्थमुचितं पुष्पं समर्पयामि। तदन्ते पितृदेवताभ्यो नमः, पितृदेवीभ्यो नमः, पितृदेवताभ्यो नमः, पितृदेवीभ्यो नमः, ध्यानं कुर्यात्। हे मातृवंशा प्रभुतावतारः, हे पितृवंशः मम पावनाश्च, पुष्पाञ्जलिः सुमनो ददातु गृहन्तु देव्यः पितरः पुनीतः, गृहन्तु देव्यः पितरः पुनीतः। पितृदेवताभ्यो नमः, ध्यानं ध्यानार्थम् अच्युतं पुष्पं समर्पयामि। गईली हमारा नगरिया बगहा। ॐ शिवं करोतु कल्याणम् आरोग्यं धनसम्पदः शत्रुबुद्धिविनाशाय मम बुद्धिप्रकाशाय दीपज्योते नमस्तुते। चन्द्रमा मनसः जातः सूर्यो जायत श्वेताद्वैशुखाशमुखादग्निरजायतः। देवदर्शनं समर्पयामि। तदन्ते अग्रहं मङ्गलपाठः। सम्मा हरिः ॐ स्वस्ति नः इन्द्रो सर्वाः स्वस्ति नः विश्ववेदाः स्वस्ति नाक्षयो स्वस्ति नः विरसते दधातु वृगणस्य मरुतः वृष्टिमातरः सुरङ्गराजो विद्यधेशो जग्मयः यज्ञे विहवामनवः स्वराज्याक्षसो विद्येनो देवायवसकमनिहं भद्रं कररे हे सूर्यामदेव भद्रं पश्येमाक्षभिर्यत्राः स्थिरैरङ्गैः वंशसन्तनो वृकसे मही देवहितं जदायुः शतविन्नु शरदु वन्दे देवा यत्र न सङ्गाजरसन्तनो नाम पुत्रासो यत पितरो भवन्ति मानो मध्यारे यतायुगन्तमदितिरधनदितिरन्तरिक्षमदितिरमाता सविता सपुत्रः विश्वे देवायदितिरपञ्जयनायदितिरजातं अदितिरजनितम्। शान्तिरन्तरिक्षगं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिः विश्वे देवा शान्तिः ब्रह्म शान्तिः सर्वगं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि गतो यतः समीहसे ततो नो भयं।